श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अध श्रीमन्नारायणीयम् एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुधिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वरसंश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचिललितात्मनि केतुमाले लीलाविशेषललितास्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम्। रम्येऽप्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मढकामढाङ्गम् संसेवतेऽपि दृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाढ्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेर्करूपमयिशाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेऽम्बुरूपमधवायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरन्धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। नारायणाखिलगुरो भगवन्नमस्ते।
नारायणाखिलगुरो भगवन्नमस्ते। अत एकविंशतितमं दशकम् जम्बुद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुवयिला वृतनाम्नि वर्षे गौरी प्रदानवनिता जनमात्र भाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम्। भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देव हयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवला कृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेष ललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकाम तनुं भजे त्वाम्। रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं हिरण्मय समाह्वय मौत्तराहम् आसीनमधृधृतिकर्मटकामटाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन्। किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो। श्रीनारदेन सह भारतकण्ठमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसखः परिपाहि भूमन्। प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपम् द्वीपे भजन्ति कुशनामनि वह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयञ्च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुटुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुसायिन् पातालमूलभुवि शेषतनुं भवन्तम् लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतकलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अत एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुव इलावृतनाम्नि वर्षे
गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमतीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्धकूड निगमोत्तरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीला विशेष ललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्ये युतीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मटकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुधिप्रभेदैः दंष्ट्राग्रघृष्टघनभृष्टगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमात्पुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेकरूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभृडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमार वपुषा महतामुपास्यः सन्ध्यासुरुन्धि मम सिन्धुश्चायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम् मध्योद्भवे भुव इलावृत नाम्नि वर्षे गौरी प्रधानवनिता जन मात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं
सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृत पूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमाणम् कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन् नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मित शोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्येषुदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथ मुनिवर्य सपर्यमाणं भक्तैकवत्सल ममत्सर हृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वय मौत्तराहम् आसीनमद्रिधृति कर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महित मन्त्रनुतिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठगरिष्ठ वर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुत रूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारत खण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिहि साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामणि वह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयञ्च शाके त्वां ब्रह्मरूपमपि पुष्कर नाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिः कल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम् मध्योद्भवे भुव इलवृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानम् सङ्कर्षणात्मकमधीश्वर संश्रये त्वाम् भद्राश्वनामक इलावृतपूर्ववर्षे
भद्रश्रवोभिरुषिभिः परिणूयमानम् कल्पान्तगूढनिगमोद्धरणप्रवीणम् ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये ह्युदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तम् मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वयमौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्ट्राग्रघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णु श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् क्लाक्षेर्करूपमयि शाल्मलइन्दुरूपम् द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथा नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Oh, so let's start, Bhagni. ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं यथ एकविंशतितमं दशकं जम्बोद्विपादिषु भगवदुपासन प्रकारवर्णनम् मध्योद्भवे पुरयीलावृत नाम्नि वर्षे गौरी प्रधान वनिता जनमात्रबाजी शर्वेण मन्त्रनुदिभिः समुपास्यमानम् संकर्षणात्मकमतीश्वर
शंस्रये त्वां भद्राच्वनामकहिलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानं कल्पान्तकूटनिगमोद्धरणप्रवीणं ध्यायामि देव अयसीश धनुं भवन्तं ध्यायामि दक्षिणकते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषै परिसेव्यमानम् उद्दुङ्गशान्तद्वला कृतिमेघसुञ्जन् ज्ञानप्रसन्न नरहरिं भगवन् भवन्तम् वर्षे प्रदीचिललिलात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रचापदिसुदैश्च निषेव्यमाणम् तस्या प्रियाय धृतकाम धनुं भजे त्वां रम्ये युधिष्ठिति खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममस्त्र विरुत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाग्वयमौत्रधराहम् आसीनमद्रिदिरिदि कर्मटकामडाङ्गं संसेवदे पुत्रगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परिषिन्मयात्मन् किञ्जोत्तरेषु गुरुषु प्रियाया तरण्या संसेवितो महिदमन्द्र नुदिप्रभेदैः दंष्ट्राग्रकृष्टगणपृष्ठगरिष्ठवर्ष्मा त्वम्बागि विघ्नुद यज्ञ वरागमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमात्मुतरूपशाली रामात्मक परिलसन् परिभागि विष्णो कीनारदेन सगभारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिक जादुजनाभिरक्षि नारायणो नरसुखः परिभागि भूमन् प्लाक्षेर्करूपमयि साल्मलयिन्तुरूपं द्वीपे भजन्ति कुशनाम्नि वह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयञ्च शाके त्वां ब्रह्मरूपमयि पुष्कर नाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरै ग्रहैश्च पुच्चादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं किं शुमारा वपुषा महता उपास्यक सन्त्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूल भुविशेषतनुं भवन्तं लोलैककुण्ठलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं भुजकाङ्गनाभिः जुष्टं भजे हरगतान् गुरुखेहनाथ नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम् मध्योद्भवे भुव इलावृतनाम्नि वर्षे गौरीप्रधानवनिता जनमात्रभाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्वोभिऋषिभिः परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदं नरहरिं भगवन् भवन्तम्
वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मित शोभनाङ्गं लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्ये रुदीचि खलु रम्यकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तं वर्ष हिरण्यमय समाह्वय मौत्तराहम् आसीनमद्रिधृतिकर्मठकामठाङ्गं संसेवते पितृगणप्रवरोर्यमायं तन्त्वां भजामि भगवन् परिचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुतिप्रभेदैः दंष्टाग्रघृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति नामनि वह्निरूपं क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च पुच्छादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्धिनरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गणाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते